हरिर्विद्यां मम सर्वरक्षां न्यस्त्याङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मास्सिगदेषु चाप पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभु पायान्द सिंहो सुरयूथपाशः।